अस्य श्लोकसन्दर्भः अस्य सूत्रसन्दर्भः उपबृंहितः। कर्तृ कर्मकर्तृपदद्वयं भावप्रधानम् इति अभिप्रेत्य स अध्याहारं सूत्रं व्याचष्टे। कर्मत्वम् इति प्रकृतस्य उपासनादीनाम् उपासनायाः कर्तृत्वम् अत्र उपासना इति पदस्य मन्ये अध्याहारः भविष्यति। साध्याहारं सूत्रं व्याचष्टे कर्मत्वम् इति प्रकृतस्य य एषोक्षिणी इत्यत्र शब्द सन्निधापितस्य कस्यचित् सम्बन्धिनो अभावात् उपासकस्य अक्षी गृह्यते। उक्तञ्च तत्र सर्वत्र व्यापकोऽपि पुरुषः दक्षिणक्षिणे अधिगतमम् उपलभ्यते, अतएव उपासकस्य पुरुषस्य एव दक्षिणयक्षिणे उपलभ्यते। य एषोक्षिणी इह शब्दसन्निधापिते संबन्धिनि लभ्ये न अतथाभूतः संबंधी ग्राह्यः। तो शब्द सन्निधापिते संबंधिनी उपासक संबंधिनी कस्यचित् संबंधिनो अभावः तत्र नास्ति। यैषोक्षिणी पुरुषः दृश्यते यश्चादित्ये स एकः, यशेक्षोक्षिणी पुरुषः दृश्यते स आत्मा। तो तत्र कस्यचित् अपि संबंधः नास्ति। कस्य अक्षिणी इति संबंधः अत्र न प्रदत्तः। उपासकस्यापि उपासकस्य अक्षी तत्र न गृह्यते इति शंका क्रियते। यह शब्द सन्निधापिते संबिंदनी लभ्ये न तथा भूतः संबंधी ग्राह्यः। नारायण परम ब्रह्म इत्यादिकं सहस्रशीर्षादि गुण कीर्तनं च न उपासकत्वान्वय विरोधी इति समर्थयिष्यत इति भावः। तो उपासकत्वे ये सहस्र नारायण परब्रह्म तत्वं नारायण परः और तत्र प्रथमे सहस्रशीर्षं देवं विश्वाक्षं विश्वसंभवम् इत्यत्र उपासकत्व अन्वय विरोधः अत्र न भवति। परमेश्वर एव परमात्मा व्यवस्थिता इति युक्तः परमात्मा नारायण हृदय पुंडरीक मध्यवर्तित्वेन उच्यते ध्येयत्वेन हेतुना इति योजना। नारायण हृदय पुंडरीक मध्यवर्तित्वेन ध्येयत्वेन हेतुना इति योजना। ध्येय एव हि ध्यानस्थान वर्तितत्वेन वक्तुम् उचितः। ध्येयत्वं च परमेश्वरस्यैव पूर्वानुवागे प्रतिपन्नम्। तत्र च परमात्मशब्दोऽपि वर्तितुमर्हति। अणोरणीयान् इति विद्योपक्रम मंत्रे विद्याया उपक्रम मंत्रे अणोरणीयान् महतो महीयान् तत्र ईयसुन प्रत्ययस्य निगूढोऽभिप्रायः प्रदत्तं श्रीकण्ठाचार्येण शिवार्गमणि दीपिकाकारेण च तस्य महामहिमयुक्तात्मनः प्रस्तुतत्वादिति भावः तन् न ननु एतावता परमेश्वरस्य एव आदित्यपुरुषान्तरवर्तित्वेनैव नारायण हृदय पुरुषीय पुंडरीक वह्निशका मध्यवर्तित्वेन अस्मदादि उपास्यत्वम् अत्र लभ्यते। अस्मदादि उपास्यत्वं तत्र न लभ्यते। नारायण हृदय पुंडरीक वह्नि तत्र नारायण हृदय सर्वं यस्य महानारायणीम् उपस्थितं स्यात् तेनैव सम्यक्तया अर्थः ऊहितुं शक्यः। तस्य मध्ये वह्निशिखा अणिर्योर्ध्वा व्यवस्थिता नीलतो यदमध्यस्था विद्युल्लेखेव भास्वरा नीवारशोकवत्तन्वी पीता भास्वत्यरूपमा तस्याः शिखाया मध्ये परमात्मा व्यवस्थितः। स ब्रह्मा स शिवः सेन्द्रः सोक्ष अत्र शिव इति पदेन तत्र शिवस्य उपास्योपासको योः अभेदव्यपेक्षया तत्र शिखाया मध्ये यः शिवः स एव उपास्य। तथा च कथं कर्मकर्तृव्यपदेशात् इति सूत्रोपपत्ति इत्याशङ्क्याः। तत यस्मात् प्रकृतो नारायण अत्र प्रकृतः अत्र उपास्यत्वं प्रकृतो नारायणो हृदयपुण्डरीकसम्बन्धित्वेन अनुवेदि ततो हृदयपुण्डरीकवर्तित्वेन उक्तस्य पूर्वानुवाक्ये हृदयवदुपास्यत्वं दृष्टतया अत्रापि पूर्वानुवाक्ये हृदयस्य हृदयपुण्डरीक
हृदपुण्डरीकैव जो विशोको इत्यादि तत्र कैवल्योपनिषत् श्रुतिः अपि वर्तते। पूर्वानुवाके हृदयवद् उपास्यत्वस्य दृष्टतया अत्रापि तदवदेव नारायणहृदयपुण्डरीकवर्तित्वेन उक्तस्य नारायणस्योपास्यत्वप्रतीतौ तन्निर्वाहाय महाज्ञेयम् इति नारायणविशेषणम्। नारायणं महाज्ञेयं ज्ञाता नारायणः परः। तो महाज्ञेयम यात्रज्ञान विभागे ये महत्ता कल्पना कुतस्मादागता तत्र अन्यत्र स्मात् याचितमण्डनन्यायेन अणोरणीयान् महतो महीयान् इति समन्वयितुम् अत्र एतेषाम् अत्र समन्वयः जातः। अणोरणीयान् तत्र अस्मिन् तु हृदपुण्डे तत्र प्रोक्तं निवारशूकवत्तन्वी पीता भास्वत्यणुपमाः। अत्र अणोरणीयान् महतो महीयान् तस्मिन् सर्वं प्रतिष्ठितं स ब्रह्मा स शिवः सेन्द्रः सोऽक्षरः परमस्वराट् अस्मिन् सर्वं प्रतिष्ठितम्। अत्र भवति महीयान् इत्यस्य समन्वयः। एवं महाज्ञेयम् इति विशेषणस्य सिद्धान्तोपयोगित्वं सूचयितुम् एव भाष्ये तावत् पर्यन्तं विषयवाक्यं लिखितं। तत्र तन्न्यायो अत्र विषयवाक्यम् एव अत्र न्यायो। तथैव अत्रापि विष्णोरूपास्य अंतर्गतिर्विवक्षिता इत्यभ्युपगन्तव्यम्। विष्णोः उपास्य विभूति अंतर्गतिः उपास्यः परमेश्वरः विष्णोः तस्य परमेश्वरस्य विष्णोरन्तर्गतिः उपास्य विभूतेः विष्णोः तत्र अंतर्गति विवक्षिता इति अभ्युपगन्तव्यं विध्यैक्यात् इति भावः। तत्र एक एव विधि तत्र ब्रह्म विष्णुरुद्राणां परमेश्वर विभूतित्वं श्रुत्यन्तरे सिद्धम् इत्युदाहरति। यो वै रुद्रः स भगवान् यो वै रुद्रः स विष्णु स वै देवी तस्मै तस्यै नमो नमः। रुद्र अथर्वशीर्षि एवमेव शिव और शिवस्य विष्णोश्च गौर्याः विष्णोश्च अविभेद विपेक्षया स्तवनं विधीयते। नारायणानुवागे विष्णुरूपास्य विभूतिविवक्षायामपि तद अनविधानकं तद अनविधानमुपासकत्वनिर्देशे नैव तल्लाभादित्याह। तत्र कश्चित् विषयवाक्यं तत्र न लिखितं। महाज्ञेयम् इत्यत्र महत् इति पदस्य व्याख्यानं तु जातं, किन्तु तत्र उपास्य उपासना कः उपास्यः कः उपासकः इति विभ्रमे सति अत्र उत्तरसूत्रम् अवतारयितुम् आशङ्कते। तत्र सहस्रशीर्षेति पुरुषसूक्ते और अत्र सहस्रशीर्षत्वादिविशिष्टं पुरुषम् उपक्रम्य तस्य निजैकांश समाप्त जगद्विशिष्टतया सकल जगदुपादानत्वम् उक्तम्। तत्र उपादानत्वं भवति अभिन्न निमित्तोपादानत्वम्। सर्वमावृत्य तिष्ठति स भूमिं विश्वतो वित्वा अत्यतिष्ठद्दशाङ्गुलं स भूमिं सर्वतः स्पृत्वा अत्यतिष्ठद्दशाङ्गि स्पृत्वा स्पर्शार्थे अस्मिन् भवति पुरुषसूक्ते गर्गे स भूमिं सर्वतः स्पृत्वा अत्यतिष्ठद्दशाङ्गुलं स्पृत्वा अत्र स्त्री स्पर्शार्थे भविष्यति कश्चित् वैदिकः प्रयोगो गर्गेन सम् नारायणस्थितः इत्यन्तेन प्रतिपाद्यते स च इत्यारभ्य प्रस्तुतस्य पुरुषस्य अचयेतु जातम् शब्दविशेषात् तस्य उपासकत्वेन अन्वयकथनम् अयुक्तम् इति शङ्का निराकरणार्थं तु यत्र उभयोः उपास्योपासकत्व यदि स्यात् चेत् ततो अन्यत्र जगदुपादानत्वासंभवात् ततो अन्यत्र पुरुषव्यतिरिक्तस्य उपादानत्वासंभवात् उतमृतत्वस्येषाना नान्यापन्था इत्यादि लिङ्गैः पुरुषसूक्तस्य परब्रह्मविषयत्वावगमात् आहत्य च अत्र परं ब्रह्म इति प्रतिपाद्यते। ब्रह्म च सर्वस्य उपास्यं प्रसिद्धम्। अतः
अत्रे न विस्मर्तव्यं यत् उपास्य ब्रह्मण ब्रह्मपरोऽयं ग्रन्थः। तो वेदांतेषु इव ये अशनायाद्यतीतः और किं भवति अपेद ब्रह्मक्षत्रादिभेदः यः सर्वात्मा सर्वभूत सर्वात्मा यः ब्रह्म तस्य अत्र विवेचनं न भवति, किन्तु सदादि विशिष्टः जगज्जन्मादि हेतुः और नियामकः तस्य ऐश्वर्यम् ईश्वरत्वं भवति धारणा और नियमनात् यः परमेश्वरः तस्य तत्प्रतिपादकोऽयं ग्रन्थः। अतएव क्वचित् ये अद्वैत वेदान्ते वेदांत रीत्या संस्कृताः ये अन्यत्र वैष्णवागमादिषु वैष्णव भाष्यादौ व्युत्पन्नाः तेभ्यः अत्र कश्चित् तेषां असन्तोषहेतवः बहवः सन्ति, बहूनि सन्ति, तथापि बहु समन्वयावसरः अदभ्रं वर्तते। अतस्तस्य अन्योन्या उपासकत्वेन अनन्वयकथनम् अयुक्तम्। अनन्वयकथनम् अन्योन्योपासकत्वेन अन्वयः न भवति इति उक्तिः न युक्तम् इति शङ्कानिराकरणार्थम् उत्तरसूत्रं प्रवृत्तं। तस्य परब्रह्मणः परमेश्वरस्य च नारायणस्य परमेश्वरस्य च अन्योपासकत्वेन अन्योन्योपासक अन्य उपासकत्वे ततस्तस्य अन्योपासकत्वेन अन्वयः न यत्र विभ्रमः जातः अन्य उपासकत्वेन अन्वय कथनं युक्तं नास्ति इति शंका निराकरणार्थम् उत्तरसूत्रं शब्द विशेषात् नारायण परम समस्त पद रूप रूपाद अत्रत्य शब्द विशेषादेव नारायणाद भिन्न भिन्नं ब्रह्म प्रतीयते अतो नारायण एव ब्रह्म इति शंका अत्र नावकाशम् आसादयति इति भावः। यदि नारायणस्य ब्रह्मत्वे नारायणाद भिन्नं ब्रह्म प्रतीयते तो नारायण एव ब्रह्म तो परब्रह्म इत्यस्य तत्र श्वेताश्वत श्रीकण्ठा अनेन श्रीकण्ठाचार्येण ये श्रुति उदारता ईशान सर्वविद्यानाम् ईश्वर सर्वभूतानां ब्रह्मादिपतिर्ब्रह्मणोदिपतिर्ब्रह्मा शिवो मे अस्तु सदाशिवो अनेन नारायणस्य अनेन शिवस्य परब्रह्मत्वं साध्यते। क्या बोबी जी? तो ये निरावरणयुक्तिशालिनः ये निरावरणयुक्तिशालिनः तान् प्रतिस्फुरति तत्परं नवः तान् प्रतिस्फुरति तत्परं नभः यत्र मेयमिति मातृघस्मरे यत्र मेयमिति मातृघस्मरे वासनापि न जगद्विभेदगा। वासनापि न जगद्विभेदका। अपि इत्यनेन तत्र वासनायाः अपि अभावः जगद्विभेदहेतूनां भिन्नवेद्य प्रधा हेतुभूतस्य मायैयमलस्य अभावे तु किमु वक्तव्यं। वासना अपि तत्र भेद प्रथात्मिका वासना अपि तत्र नावशिष्यत। सर्वो मोहायं विभव इत्येवं परिजानता विश्वात्मनो विकल्पानां प्रसरेऽपि महेशता। ये सर्वो ममायं विभवः ये क्व जानाति उन्मनी अवस्थातः समनी अवस्थायाम् अवतीर्णः जानाति कि यत्किमपि इदङ्कारास्पदं यत्किमपि तत्र मदव्यतिरिक्तम् इदन्ता स्पदम् इदन्तारूपं यत्किमपि प्रपञ्चं वर्तते तत्सर्वं ममैव अयं विभवः। तो एवं सति विश्वविकल्पानां प्रसरेऽपि समनीदशायाम् उन्मनीदशातः समनीदशायां प्राप्तः तस्य विश्वात्मना विकल्पानां प्रसरेऽपि तस्य शिवतादात्म्यं महेश्वरत्वं
न व्यभिचरति यथावत् वर्तते। तद्विपरीतेन यह शक्ति व्यापिनी अवस्थाम् अतीत्य आहत्य यह उपरि समनी अवस्थायां प्राप्तः तत्र विकल्पजाल शतैः पाशजाल सहस्रैर्निबद्धः अणुः आत्मनः शिवत्वं न जानाति तस्य महेशता तावत् न भवति और विश्वात्मनः विकल्पानां प्रसरेषु एव स तु निमग्नः भवति। अस्य अग्रिमायां कारिकायां यः सदाशिवदशायां अत्र ईश्वरदशायां किं भवति तदुक्तम् और तत्र विकल्प क्रमेण ईश्वरता पदम् तत्र क्रमेण इव ईश्वरतां पदं शुद्धविद्या तदनन्तरम् ईश्वरः शुद्धविद्यायाम् अन्तःप्रशुद्धविद्यायाम् एव त्रिदेवत्वं परिकल्प्य यद्वा शुद्धविद्यायाम् एव चैत्यातिरिक्तादशा औचिदातिरिक्तादशा तत्र अन्तःपरिस्पन्दरीत्या क्रमेण ईश्वरपदं प्राप्नोति। किन्तु यः जानाति सर्वं ममायं विभवः अहमेव विश्वात्मा विश्वाहंकृति पुष्पेण विश्वाहंकृतिः पराहंतायाः यस्य यत्र स्फारः जातः तेन तस्य महेश्वरत्वे विकल्पानां प्रसरेपि बाधा नायात् सर्वथा वर्तमानोऽपि स योगी मयि वर्तते। योगरतो वा भोगरतो वा संगरतो वा संगविहीनः यस्य ब्रह्मणि रमते चित्तं नंदति नंदति नंदति। योगरतो यदि योगरताः स्वामिनवस्थिताः तर्हि तस्य काचित् कश्चित् वैशिष्ट्यं नास्ति। यदि प्रसरानुप्रसर तत्र विश्वविकल्पानां प्रसरम् अनुसरति नितरां प्रसृताः सन्नपि तस्य बहिष्यत्वे बाधा न आयाति। अथ इदानीं शक्तिमतो व्यवहारवैषम्यं प्रदर्शयन् शक्तौ चण्डित्वम् अभिलक्ष्य सोपालम् अव्याजेन मातरं स्तौति। चण्डित्वं किं भवति? चण्डी चरिकोपे इत्यनेन विकल्पजालानां प्रहाणाय या भगवती विकल्पप्रहाणाय विकल्प विकल्प विकल्पक्षयार्थम् आद्यन्तकोटिनिभालनार्थं वाहच्छेदार्थं यद्वा आद्यन्तकोटिनिभालनार्थं भगवती यां चित्शक्तिः स्वतन्त्रा चित्शक्तिः यं रूपम् आसादयति तस्य नाम भवति चडिकोपे कोपः। वृत्तिसंहरणमेव मातरि वृत्तिसंहरणमेव मातरि यज्यते न खलु संस्तुतिक्षयः युज्यते न खलु संस्तुतिक्षयः तद्वयं च तव धामनि संवृतम् तद्वयं च तव धाम्नि सम्प्रदम् चण्डिकेयमिति चण्डिमा त्वयि चण्डिकेयमिति चण्डिमा त्वयि इयं त्वयि इयं का इमा चण्डिमा। एवं कालिदासः सोलम्भ व्याजेन मातरं स्तौ। शक्तिमतोर्व्यवहारवैषम्यं शक्तौ चण्डित्वम् अभिलक्ष्य वृत्तिसंहरणमेव मातरि व्यज्यते न खलु संस्तुतिक्षयः। संस्तुतेः परिचयस्य क्षयः भवति। अत्र संस्तुतिः परमार्थतः संस्तुतिः संस्मृतिरेव स्मृतिवृत्तिः एव भवति। संस्तुतेः क्षयः स्मृतिवृत्तेः यत्र क्षयः भवति स्मृतिवृत्तिः क्व प्रविलीयते वृत्ति विस्मरणं सम्यक् समाधिरविधीयते। समाधो वृत्ति विस्मरणम् अपि भवति। वृत्तिना चर्म मनो चर्म तत्र महावाक्यार्था वृत्तिः इतरान् वृत्तीन् प्रशमयति। कथं कटकरेणुवत् यथा जले मलं भवति धूलिः धूलिना मलीमसं जलं कटकरेणुः तां धूलिं भूमौ निस्सारयति तले निस्सारयति स्वयं च स्वात्मानं प्रविलापयति। एवमेव ये संस्तुतिक्षयः महावाक्याकारा काते स्तुतिस्तव्यपरा परोक्तिः अपरा परा उक्तिः का
शब्दात्मिका न यत्सु किं वर्तते विद्या समस्तास्तव देवी वेदा स्त्रियः समस्ता सकला जगत्सु त्वयैकया पूरितमं मयेतत् का ते स्तुतिस्तव्यपरा परोक्तिः एतत् सम्पूर्णं जगत् त्वया पूरितम् तद्व्यतिरिक्तं किमपि नास्ति शक्तिव्यतिरिक्तं कस्यापि सत्ता एव न भवति सत्तायाः सति एव शक्तिं विना किमपि न सिद्ध्यति अत एव शक्तेः सर्वात्मकत्व अनुसन्धानमन्तरेण अपरा कापि तत्परा स्तुतिः अस्मात् गुरुतरा श्लिष्टतरा स्तुतिः भगवत्या न भवति तो संस्तुति क्षयः इति पक्षे संस्तुतेः क्षयः यत्र नन्त्रनम्यभावः उत्कृष्टत्वापकृष्टत्वतारतम्यं नावशिष्यते स्वात्माभेदेन यो हि साधक वा भगवतीम् अभ्युपगच्छति तत्र भवति संस्तुतिक्षयः यत्र संस्मृतिक्षयः तत्र संस्मृतिः महावाक्यार्थाकारा वृत्तेः स्मरणं सततस्मरणेन आसादनेन जहदाजहदलक्षणादिभ्यः यत्र प्रपञ्चस्य नितरां प्रपञ्चे नितरां मिथ्यात्वबुद्धि मिथ्यात्वनिश्चय बुद्धिः दृढतरा जायते तत्र भवति संस्मृति तत्र वृत्तिक्षयः प्रमातरि वृत्तिक्षयः तो तद्वयं च तबधानि धाम्नि संवृतं वृत्तिक्षयः वृत्तिसंहरणं वृत्तिसंहरणं प्रमाणादीनां प्रमाण विपर्य विकल्प निद्रा स्मृति इति पंचानां संहरणं भवति संहरणमेव रोधः रुद्धचित्तवृत्ता वृत्ताकस्यैव स्वरूपावस्थितिर्भवति अत एव वृत्तीनां संहरणम् अत्र केवलं गुरु प्रदत्त उपायेनैव वृत्ति निरोधः भवति हठेन किमपि न सिद्ध्यति हठेन वृत्तिसारोप्यं प्राप्ताः वृत्तिं निरुध्य स्वस्वरूपावस्थितिः कथं प्राप्तुं शक्नोति अत एव अत्र भगवत्याः चित् शक्तिरेव अत्र आराध्यते वृत्तिसंहरणम् अपि भगवत्या धाम्नि एव वर्तते और संस्तुतिक्षयः संस्मृतिक्षयः वा इस संस्मृतिक्षयः समीचीनं प्रतीयते स्मृति वृत्तिः एव भवति महावाक्यार्थाकारा वृत्तिः तो तस्य सातत्यम् अपि तत्र क्षीयते भगवती एव वृत्तिविस्मरणं सम्यक् समाधिरविधीयते वृत्तिज्ञानं सुषुप्त्यादि साक्षिणी यद् वृत्तिज्ञानं भवति तत् महावाक्यार्थाकार अभेदवृत्तिः न भवति प्रलय सुषुप्ति साक्षिणी या वृत्तिः तत् महावाक्यार्थाकारा वृत्तिर्न भवति महावाक्यार्थाकारा वृत्तिः अतीव मन्दाना ये प्रपञ्चं बिभ्यन्ति व्यवहारोच्छेदं बिभ्यन्ति तेषां कृते वृत्तिज्ञानं ते गुरुणा उपदिश्यते मन्दमध्यानाम् उपकाराय किमपि मनसि स्यादेव निर्व्यापारस्य मनसि न जाने किं किं माया स्याति अत एव संस्मरणं संस्तुतिक्षयः स्मृतिक्षयः न विद्यते कथं न विद्यते यतो हि हे भगवती त्वयि एव तद्वयं वृत्तिसंहरणम् और वृत्ति संस्मृतिः उभयोः तव धाम्नि एव अवस्थितिर्वर्तते तव धाम्नि एव सम्पूर्णं संवृतम् तो हे चंडी केयमिति चंडिमा त्वयि ये सोपालंब व्याजेन यद्वा काक्वा विदग्धा उक्ति चंडिमा भवति चडिकोपे कोपादिभ्य तु बहु असुर निग्रहादिभ्य बहु प्रवृत्तिरुपेक्षिति आरभट्या भवति आरभट्या शिखंडमंडित जटा जूटनमंडस्रजा तो अत्र वृत्तिसंहरणं तत्र न भवति वृत्तिसंहार प्रतीपानां वरं संहारस्य ये प्रमाणगत संशयः प्रमेयगत संशयः नरकिं भवति संशयः विपर्ययः प्रमाणगत विपर्ययः प्रमेय असंभावना विपरीत भावना तत्सर्वम् असुररूपा ब्रह्मविद्यात्मिका भगवती या चंडिका भवति तया असुराणि निगृह्यन्ते अन्यथा ग्रहण अग्रहण येन तत्त्वग्रहणं सम्यक् न भवति तत्त्वाग्रहण हेतूनां भगवत्याः तत्र आरभट्याः विग्रहः क्रियते किन्तु अत्र केयम् इति चण्डिमा त्वया अत्र तत्तु भगवद्या तु अत्र विपरीतम् एव क्रियते त्वया विचित्रा चण्डिमा अत्र चण्डिमा नाम तव व्याकोपः अत्र विचित्रं चण्डिकेयम् इति चण्डिमा त्वया हे चण्डी हे कोपना तु अज्ञानस्य निराकरणाय अज्ञान संशय छेदनार्थं
यत् चण्डिका इति भवत्याः कोपः यः कोपः भवत्याः साध्यते तस्य कोपस्य अत्र कश्चित् विचित्र एव विनियोगः परिकीर्त्य तत्र लभ्यते। तो अत्र अन्तः परिस्पन्द अपि कोप एव भवति। मर्यादोल्लङ्घनं दृष्ट्वा कोपस्वभावो यस्य मर्यादालङ्घनं विष्णुकर्णमलोद्भूतो अन्तं ब्रह्माणम् आलयौ प्रतिप्रामाण्यं नास्ति। तदेः ब्रह्मणा यादृशः वेदाधिगतः तस्य वेदस्य कर्मस्य अंतःकरण कर्तव्याशय विशुद्धि विशुद्ध्यर्थम विनियोगः उपासनाया चित्तैकाग्रता संपादनाय ज्ञानस्य सम्यक् बोधे सति तस्य तात्पर्य निश्चये सति ब्रह्मात्मैक्यावबोधे तात्पर्यं भवति इति भवति श्रोत्रियाणां पद्धतिः। ये विष्णुकर्णमलोद्भूतं नाम अस्य भवति वेदानाम् अन्यथा ग्रहणं परिकल्प्य येषां मतान्तराणि प्रवृत्तानि ते भवन्ति मधुकैटभौ। तो येषां निग्रहाय भगवत्या कोपः अभवत्। नेत्रासिनासिकाव ये कोप अतिकोपनस्वभावः। किन्तु यत्र वृत्तीनां संहरणम् अपेक्षते यत्र वृत्तीनां संस्मृतेः संशयः अपेक्षते तत्र तु महद्धैर्यापेक्षा। कथयति यद् कुशाग्रेण यः समुद्रं रिक्तीकर्तुं यादृशं धैर्यम् अपेक्षते तादृशं धैर्यं मनोनिग्रहार्थम् अपेक्षते। तो प्रमातरि प्रमातरि मातरि प्रमातरि दृष्टरि वृत्तीनां शक्तीनां ज्ञानेच्छा क्रियात्मकम्। अत्र वृत्तिपदेन ज्ञानेच्छा क्रियाणां वृत्तयः व्याख्यातारेण स्वीकृता। ज्ञानेच्छा क्रिया इति पदेन वृत्तयः पुराद् गोचरी भूचरी केचरी प्रति मुद्राणाम् अपि वृत्ति इति तत्र प्रसङ्गः प्राणवृत्तीनामपि अत्र सङ्गतिः सम्यक् भवति। पाञ्चजन्याधिकरणे भगवता भाष्यकारेण पञ्चजनाः पञ्चप्राणा एव भवन्ति तत्र प्रमाणविपर्ययविकल्प निद्रास्मृत्याकारा वृत्तयः न भवन्ति इति सर्वथा निराकृतः। तो वृत्ति इति पदेन वृत्तिः शक्तीनाम् इच्छाज्ञानक्रियाणां वस्तुतस्तु सर्वशक्तीनाम् उपलक्षणभूता इमास्तिस्रः ज्ञानेच्छा क्रियात्मिका वृत्तयः। तो आसामेव अवान्तरभेदाः तत्र अंतर्भाव तिरोभावाभ्यां वृत्तीनाम् आनन्त्यं व्यासः लिखति चित्तनदी उभयतो वाहिनी वहति पुण्याय वहति पापाय च इदानीं प्राग् विवेक प्राग् भार निम्ना भवति तदानीं पुण्याय प्रवहति इदानीं विवेक प्राग् भार अविवेक प्राग् भारेण तदानीं पापाय भवति। तो एवं वृत्तयः असंख्याताः भवन्ति। पंचवृत्तयः और क्लिष्टाक्लिष्ट इति विभागस्तु निग्रह सौकर्याय एव प्रपञ्चितम्। अन्यथा वृत्तीनां तु कश्चित् असंख्याता वृत्तयः भवन्ति। सर्वा अपि नद्यः समुद्रं संगत्य समुद्रनाम्ना यो विधीयन्ते न तु तत्तन्नामकारादि नाम आकारादि प्राक्तनसंस्तवस्य परिचायक वा तत्र सम्भवः अवधाम्नि शक्तितेजसि तु तद्वयं नामरूपात्मकमिदम् अस्तित्वं परिचयात्मकं चिद तद्व्यक्तिरूपं चास्तित्वम् इति एतद्वयं संवृतं सुरक्षितं सञ्चितं च अस्ति। यथा नद्यः सन्दमाना समुद्रे स्तङ्गच्छन्ति नामरूपे विहाय एवं विद्वान् नामरूपाभिमुक्तः परात्परं पुरुषमुपैति दिव्यम् इति काठकश्रुतिः अपि एवमेव ज्ञापयति। नामरूपात् नामानाम् आनन्त्यं रूपाणाम् आनन्त्यं तत्रेषां तन्नाना अनुरूपग्राह्यग्राहकभेदात् यः प्रपञ्चप्रसरः वर्तते तत् सर्वं संहृत्य तो संहरणशीलम् और वृत्तीनां संहरणम् और एतेषामपि स्मृति संस्मृतेरपि संहरणं यदा भवति तत्र उभयोः भगवत्याः चिदात्मिकायां चित्शक्तिरूपिण्याम् उभयोः एव तत्र संस्थितिः विद्यते। तो तत्र कोऽयं तव चण्डिके तत्तव कीदृशं ये अनुग्रह तव कीदृशी तव विलक्षणा तव चण्डिमा अविद्या तत्कार्याणां संहाराय या यत्त्वया कोपः आसाद्यते तद् विलक्षणं खलु तत् अन्यत्र नौपरिचित्ते कृपा समरनिष्ठुरता च दृष्टा। किं वर्तते देवी दिवाकरमावाग चित्ते कृपा
त्वय्येव देवी जननी भुवनत्रयी ते कृपा समरे नैष्ठुर्यं तदन्यत्र न भवति केवलं मातरि एव भवति माता यदि बालकः औषध्यादि सेवनं न करोति तस्मै सामदामदण्डभेदेन आदौ किमपि चूडावर्धनादिवचनवत् चूडावर्धनं ते भविष्यति अतएव त्वया आमदुग्धं पेयम् इति पाययितुमेव तत् ब्रूते यदि बालकः न स्वीकरोति तदानीं रौद्ररूपम् आसाद्य तं प्रताडयत्य भीषयत्य तो एनम् उद्दिश्य प्रोक्तं कि तव ये विलक्षणं ये चण्डिमा भवत्या चण्डिमा ये कोपः केयम् इति केयं चण्डिमा त्वयि चण्डिकेयमिति चण्डिमा त्वयि अर्थात् ये विलक्षणा भगवत्याः विलक्षणः कोपः येन भगवती अविद्या तत्कार्याणां संक्षयाय तत् आर्भटीम् आसात् चण्डी नाम आर्भटी एव साहित्ये चण्डी आर्भटी आर्भटी एव भवति चण्डिका इदानीं विविधाक्षराङ्गमययन्त्रैः देवी पूजनपरम्परां लोके अनादिकालात् समागतां समर्थयत् तो ये तो एकः भवति अतीवन्तर्मुखतया यैः लब्धस्फटिकाः तेन च प्रक्षीणपाशजालाः और अवकृतमलसम्पर्काः तेषां धन्यानां केषाञ्चित् कृते भवति वृत्तिसंहरणम् और वृत्तिसंहरणं तदनन्तरं संस्मृतिक्षयः यद्वा संस्तुतिक्षयः संस्तुतिक्षयः मे रोचते त्वदीयाभिर्वाग्भिर्तव जननि वाचां स्तुतिरयम् इयम् अर्थात् तत्र वागात्मिकायाः स्तवने यदानीं स्तोतास्तुत्यस्तवनभावः यदानीं नावशिष्यते प्रपञ्चो यदि वक्तव्यः सोऽपि शब्द विवर्जितः स्तुति इत्यादीनां भवति वस्तुस्तुतिर्भवति वैखर्याः मध्यमायां पश्यन्त्याः परायां प्रविलापनम् एव भगवत्याः स्तुतिः इति वर्तते ये तो वचोभिः शब्दात्मिका सुन्दरविषामधानं तत्सर्वं भगवत्या एव रूपं तो भगवत्याः रूपेण भगवत्याः स्तवनं तत् केवलं मन्दमध्यानां कृते भवति ये अन्तर्मुखतया ये स्थिताः योगी महायोगिनः तेभ्यः भगवत्या मौनेनैव स्तवनं क्रियते भगवत्या काम्यमनोरथसिद्धये तत् अतीव उत्तमाधिकारिणां कृते तत् एतावता यदुक्तं तत् सर्वेषां कृते नास्ति तो ये मन्दमध्यानां कृते कश्चित् उपायः स्यात् तत् उपायः महाकविः इदानीं निर्दिशति भूतयन्त्रनिलयास्तवाम्बिके भूतयन्त्रनिलयास्तवाम्बिके शक्तयोऽक्षरकवृन्दमास्थिताः शक्तयोऽक्षरकवृन्दमास्थिता त्वत्पदं हि विषयामृता सवैः त्वत्पदं हि विषयामृता सवै स्वस्ववृत्तिकुसुमैर्जयन्त्यमोः स्वस्ववृत्तिकुसुमैर्यन्त्रमोह अब इदानीं त्रिप्रकारा भगवत्या सपर्या भवति परा अपरा परापरा भगवत्याः स्वरूपमपि त्रिप्रकारं मूर्तिस्ते जननी त्रिधामघटिता स्थूला स्थूलातिसूक्ष्मा परा स्थूला स्थूला मूर्तिः भवति विग्रहादिषु यत् भगवत्या रूपं दृश्यते स्थूला मूर्ति स्थूला सूक्ष्मा मूर्ति भगवत्या भवति यन्त्रविग्रहादौ श्रीचक्रम् और यद् देव्याः यद् यन्त्रं वर्तते नानाविधानि यन्त्राणि यत् तत्र गौडपादरत्नसूत्रे सर्वे देव्याः एकैकस्याः नित्यायाः यन्त्राणाम् एव तत्र निस्तरः नास्ति असङ्ख्याका यन्त्राः भवन्ति केवलम् अस्मिन् कति लक्षपरिमिताः घट अर्गलादिमन्त्राणां तन्त्रराजतन्त्र इति ग्रन्थे लक्षाधिकाः यन्त्राः भूतयन्त्रनिलयाः तवाम्बिके भूतलिपिः पञ्चमहाभूतेषु भगवत्याः यद्वा कलात्मिकायाः यद्दर्शनं क्रियते अम्बिके शक्तयोऽक्षरकवृन्दमास्थिताः तो भूतयन्त्रे या हे भगवती अक्षरवृन्दस्य या स्थितिः या शक्तयः श्रीचक्रे
एकनवतिशक्तयः भवन्ति। तो एवम् अक्षरात्मिका च ता शक्ति अक्षरात्मिका भवन्ति। तो यः अक्षरगवृन्दरूपेण या शक्तयः तव हे अम्बिके तव या शक्तयः तत्र अक्षरवृन्दरूपेण आस्थिताः त्वत्पदं हि विषयामृता सवै। तो त्वत्पदं तत् एभ्यः उत्तीर्णं येभ्यः अतीतं यत्तव पारमार्थिकं शिवा विना भावभूतं यत्तत्तव तत्पदं भवति तत्र विषय अमृता सवै शब्दस्पर्शरूपरसगन्धादिभिः सकलैरिन्द्रियैः विषयान् भुञ्जानः। परा पूजा वरिवस्या रहस्यकारः लिखति शिष्यः स्वसहस्रारचक्रे स्थितस्य गुरोः अनाहतचक्रे संसर्पन् नादश्रवणेन सकलकरणैः इन्द्रियैः विषयान् भुञ्जानः कञ्चित् कालं निर्विकल्पतया अवस्थान परोऽयं गन्धसन्दर्भः कञ्चित् कालम् अवस्थानं परा पूजा इति संदर्भ इति अर्थपरोऽयं ग्रन्थसन्दर्भः। एवं लिखति वरिवस्याकारः वरिवस्य रहस्याकारः भास्करानन्दनाथः। तो ये विषयामृता सवै त्वत्पदम् अत्र विषयाणां शब्दस्पर्शरूपरसगन्धानाम् इन्द्रियैः तत्तत् विषयाणाम् उपलब्धिरस्तु इति आवाहनम्। यत्र तु अशब्दमस्पर्शमरूपनित्यमगन्धवच्च इति शब्दादिभ्यः परतरं प्रत्यगात्मनि चित्तं निधेयं तत्र एभ्यः अतीतः स्यात्। इन्द्रियेभ्यः परा यर्थः यर्थेभ्यश्च परं मनः मनसस्तु परा बुद्धिरात्मा महान् परः। तत्र अर्थेभ्यः इन्द्रियेभ्यः अर्थः अर्थेभ्यः मनः मनसा बुद्धिः महत्तत्वं महत्तत्वात् परमव्यक्तम् अभ्यत्ताद् परतरे पुरुषे तत्र पूर्वतरं परित्यज्य अवस्थितिरुक्तम्। किन्तु यत्र भगवत्या सार्वात्म्यं तत्र भवति चलिस्वा तस्मात् शब्दार्थचिन्तासु न सावस्थानयास्यो। शब्दसु अर्थसु चिन्तासु ईदृशी कापि अवस्था नास्ति यत्र यत्र शिवः नास्ति। धावन वा यत् पदं गच्छेत् तत्र स्पन्दः प्रतिष्ठितः। अतिक्रुद्धप्रहृष्टो वा किं करोमीति वा मृषन् धावन वा यत् पदं गच्छेत् तत्र स्पन्दः प्रतिष्ठितः। तो तत्पदं हि विषयामृता सवैः विषयरूप अमृत विषय अमृतः। अत्र विषयान् विषयत्यजः भवति मुमुक्षूणां। स एव अष्टावक्रमुनिः प्रथमे श्लोके जनकम् उपसन्नं जनकम् उपदिशति मुक्तिम् इच्छसि चेत् तात विषयान् विषयत्यज क्षमार्जवदया तोष सत्यं पीयूषवद् भज। अग्रे लब्धात्मज्ञानाय जनकाय स एव कथयति कि सेवन्ते कृतचाटवः विषयदस्यवः येभ्यः भीतः त्वं समाधिगुहां प्रविष्टः विषयेभ्यः भीतः ते विषयाः इदानीं कृतचाटवः भृतकवत् तव सपर्यां करिष्यन्ति। अतएव उक्तं विषयामृता सवैः स्वस्ववृत्तिकुसुमैर् अमूः जयन्ति। यत्किमपि आस्वाद्यते रसनया आस्वाद्यते नासा घोणपुटेन आजिघ्रियते चक्षुषा अवलोक्यते और त्वचा स्पृश्यते कर्णेभ्यः कर्णात् यत् श्रूयते तत्सर्वं यद्यद् कर्म करोमि तत्तखिलं शम्भो तवाराधनम्। जपोजल्पः शिल्पं सकलमपि मुद्रा विरचनं गतिः प्रादक्षिण्यं क्रवणवशनाद्याहुतिविधि प्रणामः संवेशः सुखमखिलमात्मार्पणदृशा। विषयामृतैः त्वत्पदं स्वस्ववृत्तिकुसुमैः अमूः जयन्ति। ये उत्कृष्टतरा साधवः ये भूतयंत्र इत्यादिषु एव भगवतीं समर्जयन्ति तेषाम् अत्र भूतयंत्र इति द्विप्रकारः भवति। एकस्तु भूतयंत्र लिप्य अक्षर यथा 9 प्रकाराः 11 प्रकाराः श्रीयन्त्राः मणिमयः सुवर्णमयः फलकादि रजतमयः तद्भवति पृथक् बाह्य तत्र बाह्यार्चनं भवति। आकाशयंत्रे मातृकाचक्रे अभ्यन्तरी पूजा भवति। तत्र वृत्तिकुसुमैः
तत्स्पर्शरूपरसगन्धा गन्धानां यत्र तद्भवति तत्सर्वं तस्मिन् व्याप्तां भगवतीम् एवं समर्प्यते तर्हि एव पूजापद्धतिषु उच्यते रामसलाई महाभागा तादात्म्येन समर्पयेत् भवतां श्रीचक्रार्चनम् अनवरतं चलति किम् अच्छा जी तो अस्य समय कति जातः ओम नमो हम पदार्थाय लोकानाय भेदवे सच्चिदानंद रूपाय शिवाय परमात्मने ओम नमः शिवाय सततम पंचकृत्य विधायिने चिदानंद घन स्वात्मा परमार्थावभासिने नमो नारायण